अयं सन्धिः प्रायः अस्माभिः न्यूनं प्रयुज्यते, अतः आचार्याणाम् अनुमत्या मया अत्र स्थापितः। सर्वेषाम् अस्मिन्नपि सन्धौ ध्यानं गच्छेयुः। वयं प्रायः सन्धिं कृत्वैव लिखामः, अन्यथा पृथगेव लिखामः। सन्धिम् अकृत्वा लिखितुम् इच्छा वर्तते चेत् अनया रीत्यापि बहुधा अस्माकं पार्श्वे मार्गाः वर्तन्ते। शब्दविषये तावत् न गच्छामः। भारते 18 संस्कृतविश्वविद्यालयाः वर्तन्ते। तेषु प्राचीनतमः विश्वविद्यालयः सम्पूर्णानन्दसंस्कृतविश्वविद्यालयः विगतेभ्यः 35 वर्षेभ्यः अयं विश्वविद्यालयः अनवरतं प्रचलति। भिन्न शासनक्रमे भिन्नेन नाम्ना अयं विश्वविद्यालयः प्राचलत्। स्वातन्त्र्योत्तरं प्रायः अयं सम्पूर्णानन्द संस्कृत विश्वविद्यालयः इति नाम्ना इदानीं परिचीयते। पूर्वम् अनेनैव विश्वविद्यालयेन सम्बद्धाः संस्कृतविद्यालयाः गुरुकुलानि च आसन्, परन्तु प्रादेशिकस्तरे भारते यदा विश्वविद्यालयानां संरचना आरब्धा तदानीं तत्तत् प्रदेशेषु संस्कृतविश्वविद्यालयाः अपि उद्घाटिताः। अतः तत्र प्रदेशे विद्यमानाः पाठशालाः तत्तत् प्रदेशीयैः एव विश्वविद्यालयैः सह सम्बद्धाः इति कृत्वा इदानीं यद्यपि वैधानिकरूपेण अयं विश्वविद्यालयः सम्पूर्णे भारते अथ च भारतात् बहिरपि वर्तते, अथापि आधिक्येन उत्तरप्रदेशे एव सम्बद्धः वर्तते। प्रायः 600 गुरुकुलानि पाठशालाः अनेन सह सम्बद्धाः वर्तन्ते। संस्कृतशोधस्य आरम्भोऽपि अस्मादेव विश्वविद्यालयात् भारते जातः। अत्र वस्तुतः सर्वप्रथमं शोधकेन्द्ररूपेणैव अयं विश्वविद्यालयः स्थापितः आसीत्। ग्रिफिथ इत्यादि नामानि पूर्वमपि आगतानि। ये आङ्ग्लशोधकर्तारः, ब्रिटिश् शोधकर्तारः आसन्, ते सर्वेपि अस्मिन् विश्वविद्यालये अधीत्य शोधकार्यं कृतवन्तः। अत्र इदानीं मया साम्प्रतिकी स्थितिः का वर्तते इति उपस्थापनीयमस्ति। मम अस्य पत्रस्य स्रोतांसि वर्तन्ते तत्र विश्वविद्यालयेषु विद्यमानानि शोधनीतिपत्राणि, यानि प्रायः सर्वेषु विश्वविद्यालयेषु अन्तर्जालपुटे उपलभ्यन्ते। अहं स्वकीयविश्वविद्यालये अपि तत्र शोधसमितौ वर्ते, अन्यत्र विश्वविद्यालये अपि शोधसमितौ कार्यं कुर्वन् अस्मि। तत्सर्वं मनसि कृत्य तत्र विश्वविद्यालयेषु किं जायमानम् अस्ति इति किञ्चित् अत्र सर्वम् अध्ययनं कृत्वा उपस्थाप्यते। अत्र तावत् अनुसन्धानं यद् वर्तते संस्कृतविश्वविद्यालयेषु तस्य मूलं किम् इति विषये यदा विचारयामः, अस्माकं या शिक्षापद्धतिः वर्तते, अध्ययनस्य कृते या पद्धतिः अस्माभिः अङ्गीकृता, निश्चप्रचं तस्यामेव पद्धतौ शोधकार्यमपि प्रचलति इति अवश्यं वक्तव्यं। परन्तु इदं सर्वं किं भवति, औपचारिकं भवति। यतोहि इदानीमपि अस्माकं पारम्परिकी या पद्धतिः वर्तते सा पद्धतिः अस्माभिः सर्वथा न परित्यक्ता, न वा विश्वविद्यालयपरिसरे न वा महाविद्यालयेषु। औपचारिकी या पद्धतिः वर्तते सा केवलं संख्यापूर्तये अथ च
मान्यतायाः सुस्थिरतायै एव प्रयुज्यते। वस्तुतः अध्ययनम् अस्माकं पारम्परिकरीत्या एव प्रचलति इति कृत्वा तदध्ययनं तेन अध्ययनेन जातस्य ज्ञानस्य यदा शोधरूपेण परिणामः भवति तत्र शोधकार्येपि उभयविधं तत्र तावत् उभयविधा छाया तत्र उपलभ्यते। अतः शोधकार्यमपि औपचारिकं मूलकं किञ्चित् अथ च परम्परामूलकं किञ्चित् इति उभयं सम्मिश्रितं भूत्वैव शोधकार्यं निर्गच्छति। अतः अनुसन्धानपद्धतेर्मूलमपि अस्माभिः उभयथा विभज्यैव अवगन्तव्यम्। अत्र पाश्चात्य दृष्ट्या यदा अध्ययनं विभक्तं तत्र मध्ये मध्ये अध्ययनस्य परिभाषाः भिन्नाः भिन्नाः अभूवन्। कदाचित् अध्ययनं नाम पदार्थानां ज्ञानसङ्कलनम् इति परिभाषा दत्ता, कदाचित् पदार्थानां ज्ञानसङ्कलनमेव अध्ययनं नास्ति अपि तु तस्य अनुभवोऽपि अध्ययने समाविष्टः इति एवं परिभाषा कदाचित् दत्ता। एवम् अनया रीत्या परिष्कारं कुर्वन्तः ते इदानीम् अस्यां स्थितौ प्राप्तवन्तः सन्ति यत् अध्ययनं नाम स्वबुद्ध्या स्वरीत्या पदार्थस्य ज्ञानं यदस्ति तदेव अध्ययनं। तत्र प्रवृत्तिः अस्माकं बाल्यकालादेव अपेक्षिता यत् स्वबुद्ध्या एव कश्चित् किञ्चित् जानीयात् इति। इत्युक्ते कस्माच्चित् पदार्थाः गृहीतव्याः इत्यपेक्षयापि स्वयं सङ्कलय्य तेन ग्रहीतव्यमिति एकः कश्चित् सिद्धान्तः प्रस्फुटितो वर्तते। तस्मिन् सिद्धान्ते वयं शोधकार्यमपि अध्ययनेन सह सम्बद्धं कृत्वैव पश्यामः। अस्यां स्थितौ इदं शोधकार्यं सम्पूर्णे भारते तत्र तत्र पाठ्यग्रन्थेषु उपलभ्यमानं सर्वत्र दृश्यते यत् बाल्यकाले अपि यद् अस्माभिः अध्ययनं क्रियमाणं वर्तते तस्मिन्नपि अध्ययने शोधस्य कश्चित् अंशः अवश्यं प्रविष्टो वर्तते। निश्चप्रचमेव शोधाय पूर्वं तस्मिन् विषये विज्ञता अपेक्षते। अतः बाल्येषु विज्ञानस्य अभावात् शोधकार्यं न प्रवर्तेत, अथापि आंशिकरूपेण शोधकार्यं तत्रापि अपेक्षितम् इति कृत्वा अस्माभिः यद्यपि प्रतिशतम् इदानीं तथा औपचारिकरीत्या निर्धारितं नास्ति, अथापि यावन्तः पाठाः वर्तन्ते प्रतिपाठं शोधस्य कश्चिदंशः अवश्यं सर्वत्र निवेशितो वर्तते। तया रीत्या वयम् अनुसन्धानस्य औपाधिकस्तरान् यदा पश्यामः तदा यावन्तः स्तराः शिक्षायाः वर्तन्ते सर्वेपि स्तराः अत्र प्रविशन्ति। वयं पश्यामः लघुबालकानां कृते बालक्रीडा पाठशाला यदा भवति तदानीमपि परियोजनां काञ्चित् प्रयच्छामः। तथैव प्राथमिकाध्ययनेपि परियोजनामाध्यमेन वयं छात्रान् शोधकार्ये प्रवेशयामः। एवं माध्यमिकाध्ययने तु प्रयोगाः अपि आरभ्यन्ते अध्ययने इति कृत्वा तेषां कृते काश्चन विशिष्टाः परियोजनाः दीयन्ते। एवं स्नातकस्तरे विशेषतः शिक्षानीतेः परिवर्तनानन्तरम् एवं स्नातकस्तरे विशेषतः शिक्षानीतेः परिवर्तनानन्तरम् इदानीं स्नातकस्तरात् विशेषतः शोधे अवधानं दातव्यम् इति कृत्वा वयं पाठ्यक्रमद्वयमेव स्थापितवन्तः स्मः, यत्र स्नातकः निर्धारयेत् यत् मया शोधमूलकम् अध्ययनं कर्तव्यमस्ति अथवा अध्ययनम् आधिक्येन शोधश्च न्यूनेन रूपेण अनया रीत्या कर्तव्यमस्ति इति निर्धार्य सः एकस्मिन् पाठ्यक्रमे प्रविशति इति। एवं पाठ्यक्रमद्वयमेव निर्धारितं वर्तते। तत्र परास्नातकस्तरे वर्षचतुष्टयस्य पाठ्यक्रमः शोधसहितः पाठ्यक्रमः, वर्षत्रयस्य पाठ्यक्रमस्तु शोधरहितः पाठ्यक्रमः इति अस्माभिः तत्र सर्वैरपि विश्वविद्यालयैः अङ्गीकृतः वर्तते। इदानीं अस्मिन् पाठ्यक्रमे
द्वितीयवर्षे छात्राः अधीयानाः सन्ति। यद्यपि वर्षचतुष्टयस्य पाठ्यक्रमे कः प्रविष्टः इति एतावत्पर्यन्तं निर्धारणं नैव जातमस्ति, अथापि सः पाठ्यक्रमः अस्माभिः निर्मितः, स्थापितः, प्रवर्तितश्च वर्तते। एवं परास्नातकाध्ययनेपि शोधकार्यं तत्र निविष्टम्। अत्र विशेषतः परास्नातकस्तरे एकं पत्रं शोधप्रविधेः पृथक्तया निर्धारितं वर्तते। तत्र शोधप्रविधेः एकं पत्रम् अवश्यमेव पठनीयं भवति। स्नातकस्तरेपि आभ्यन्तरपरीक्षा या भवति तत्र 25 अङ्कानां या परीक्षा वर्तते, तस्यां परीक्षायां परियोजना अपि काचित् निवेशिता वर्तते। छात्रेण सम्बद्धविषये ईषत् किञ्चित् अन्विष्य स्वग्रन्थ स्वयं लिखित्वा दातव्यं भवति। एवं अनया रीत्या स्नातकस्तरे परास्नातकस्तरे च अस्माभिः शोधकार्यम् आरब्धं वर्तते, येन शोधस्य प्रवृत्तिः छात्रस्य स्यात्। तत्र नूतनं किञ्चित् छात्रेण उद्भाव्यते इति नैव अपेक्षा क्रियते, अपि तु पुरातनानां शोधानाम् अनुवादोऽपि शोधप्रवृत्त्यर्थं भवति इति कृत्वा इदं सर्वम् अस्माभिः तत्र आयोज्यते। इतः परं ये वर्षचतुष्टयस्य शोधपाठ्यक्रमं नाङ्गीकुर्वन्ति तेषां कृते विशेषतः लघुशोधप्रबन्धस्य काचित् व्यवस्था वर्तते। प्रायः 50 पृष्ठपरिमितस्य अयं शोधः भवति। परास्नातकस्तरे अयं शोधः वर्तते। एवं लघुशोधनिबन्धः तत्र तावत् अवश्यं प्रस्तोतव्यः इति कृत्वा पाठ्यक्रमे एव अयम् अंशः निवेशितः। इतः परं विद्याविशारद इति पाठ्यक्रमः कश्चित् प्रचलति स्म, परन्तु इदानीं या नीतिः आरब्धा, अस्यां नीतौ विद्याविशारदस्य कृते निषेधः वर्तते। अतः अयं विद्याविशारदः अंशः सम्भवतः शनैः अपगमिष्यति। ये अत्र प्रविष्टाः वर्तन्ते ते इदानीमपि विद्याविशारदपाठ्यक्रमं समापयन्तः सन्ति। इतः परम् औपचारिकशोधकार्यक्रमः तत्र तावत् विद्यावारिधिः, विद्यावाचस्पतिः इति सर्वैः अवगम्यते। अग्रे गच्छामि। एवं औपाधिकस्तरे इदानीम् अनुसन्धानेषु अनुशोधवृत्तिः एका काचित् वर्तते। अत्र तावत् यः शोधकार्यं समापितवान् अस्ति, विद्यावारिधिः वर्तते, स एव अत्र अर्हो भवति। तस्य कृते विशेषतः वृत्तिः काचित् दीयते, परन्तु न तु स्वातन्त्र्येण, अपि तु कस्यचित् आचार्यस्य सन्निधौ यथा शोधकार्यं करोति स्म तथैव अयं परियोजनामाध्यमेन किञ्चित् शोधकार्यं करोति। इदं शोधकार्यम् अध्यापन समान योगक्षेमं भवति इति कृत्वा तस्य योग्यता विशेषता दत्ता वर्तते। अतः पदोन्नत्यै अथ च यत्र नूतनेषु पदेषुपि अर्हतां वयं पश्यामः, तत्र यावत् कालम् अस्मिन् शोधे तेन अतीतं वर्तते तावत् तस्य अनुभवोऽपि तत्र योजितो भवति इति इदं किञ्चित् विशिष्टं वर्तते। अतः परं नियुक्ताः ये जनाः सन्ति, केचन स्वातन्त्र्येण अपि चिकीर्षवः, तेषां कृते धनाधारेण लघुशोधपरियोजना इति 5 लक्षपरिमित परियोजना काचित् 5 लक्षतः 40 लक्षपर्यन्तं परियोजना इति नाम्ना, अथ च बृहत् परियोजना इति 40 लक्षेभ्यः अग्रे अधिकधनसाध्यं यत् शोधकार्यं वर्तते, धनाधारेण अस्य विभागः शासनेनैव कृतः वर्तते। एवम् अनया रीत्या अस्माभिः शोधकार्याणि क्रियमाणानि सन्ति। अत्र तावत् शोधलेखसन्दर्भे अपि विविधाः विभागाः निर्धारिताः वर्तन्ते। अत्र काचित् विद्वत् समवायेन प्रकाशिता वर्तते चेत् तत्र यदि एकः लेखः प्रकाश्यते चेत् तस्य अङ्कत्रयं लभ्यते। परिशीलितपत्रिकायां विद्वद्भिः परिशीलितपत्रिकायां यदि तत्र तावत् शोधलेखः प्रकाश्यते चेत् तत्र 7 अङ्काः लभ्यन्ते। परिशीलित अन्तर्राष्ट्रीयपत्रिका यदि भवति चेत् तत्र तावत् 10 अङ्काः लभ्यन्ते। विश्वविद्यालय अनुदान आयोगेन काश्चन पत्रिकाः सूचीबद्धाः वर्तन्ते। तासां पत्रिकाणां योग्यतां दृष्ट्वा, व्यवस्थां दृष्ट्वा, परिशीलनप्रकारं दृष्ट्वा इदं सर्वम् आलोच्य काश्चन पत्रिकाः निर्धारिताः वर्तन्ते। तासु पत्रिकासु यदि
शोधप्रबन्धः शोधलेखः प्रकाश्यते चेत् तत्र तावत् 25 अङ्काः लभ्यन्ते। इमे अङ्काः क्वचित् आवेदनकरणे अथ च वृत्त्युन्नत्ते अपि प्रयुज्यन्ते। अङ्कानाम् आधारेण एतेषां शोधानां गुणवत्ता अपि निर्धारिता। अत्र तावत् स्वातन्त्र्येण अपरिशीलितलेखने केचन शोध प्रबन्धाः एवं लिख्यन्ते। तत्र तावत् कस्मिंश्चित् ग्रन्थे पाठ्यांशलेखनं, प्रस्तावनालेखनं, प्रकरणलेखनं, ग्रन्थलेखनम् अथवा सम्पादकीयं कस्यचित् ग्रन्थस्य सम्पादनम् अनया रीत्या स्वातन्त्र्येणापि केचन शोधलेखाः प्रकाशयितुं शक्यन्ते। एतेषां कृते अपि पृथक् पृथक् भारः कश्चित् दत्तः वर्तते। अत्र प्रकाशनस्य या प्रामाणिकता वर्तते अथवा प्रसिद्धिर्वर्तते तां प्रसिद्धिं मनसि कृत्य अपि अस्माभिः कश्चित् विभागः कल्पितो वर्तते। तत्र स्थानीयप्रकाशने यदि किञ्चित् प्रकाशितमस्ति चेत् तस्य भारः कश्चित् न्यूनः, राष्ट्रीयप्रकाशने यदि किञ्चित् प्रकाशितं चेत् तस्य भारः तस्मात् अधिकः, अन्ताराष्ट्रीयप्रकाशनेन यदि कश्चित् ग्रन्थः प्रकाश्यते चेत् तस्य भारः ततोपि अधिकः इति अनया रीत्या शोधप्रबन्धः स्वातन्त्र्येण गृहे उषित्वा लिखितोपि सः अस्माभिः परिगण्यते। अत्र तावत् अन्ये सर्वेपि शोधाः प्रायः स्वातन्त्र्येण विधीयन्ते, परन्तु एकः शोध कार्यक्रमः यः वर्तते अत्यन्तं नियन्त्रितो वर्तते। तत्र सर्वत्र विश्वविद्यालयेषु नियमाः नीतयः इदं सर्वं निर्धारितं वर्तते। तत्र विश्वविद्यालय अनुसन्धान आयोगेनापि तस्य कृते केचन नियमाः प्रदत्ताः सन्ति। विश्वविद्यालयाः तान् नियमान् आलोच्य तावत् इमं पाठ्यक्रमम् आयोजयन्ति, शोधपाठ्यक्रमम्। अतः अस्मिन् विषये अहं किञ्चित् प्रवेष्टुम् इच्छामि। अत्र तावत् विद्यावारिधि इति वर्तते। अत्र अस्माभिः नेपालेपि अयं पाठ्यक्रमः बहु कालात् आरब्धो वर्तते। अत्र विद्यावारिधौ का तावत् प्रक्रिया वर्तते, यस्यां प्रक्रियायाम् एकः कश्चित् छात्रः नूतनं कञ्चित् विषयम् उद्भावयितुं शक्नोति। का व्यवस्थाः वर्तन्ते इति कृत्वा वयं किञ्चित् पश्यामः। अत्र तावत् सर्वप्रथमं अस्मिन् पाठ्यक्रमे, अस्मिन् शोधपाठ्यक्रमे प्रवेशाय काचित् अर्हता निर्धारिता भवति। स्वकीयविषये यदि कश्चित् 55% अङ्कान् लब्धवान् अस्ति स्वकीयविषये परास्नातकस्थले स्नातकोत्तरस्थले चेदेव सः शोधकार्ये प्रवेष्टुम् अर्हः इति अस्माभिः मन्यते। वस्तुतः विषयमेव यः न जानीयात् तस्य कृते शोधस्य नूतनस्य पदार्थस्य ग्रहणस्य कुतः अवसरः। अतः अत्र अर्हता निर्धारिता काचित् वर्तते। एवं अस्य कृते सर्वैरपि विश्वविद्यालयैः विज्ञापनं कर्तव्यम्, अथ च तत्र पञ्जीकरणं ग्रहीतव्यम्। एवं पञ्जीकृतानां छात्राणां विवेकः परिशीलनं कर्तव्यं। तत्र विविच्य ये छात्राः अर्हाः वर्तन्ते तेषां कृते एव परीक्षायां प्रवेशः कर्तव्यः। परीक्षा अत्र शोधकार्ये प्रवेष्टुं विविधाः परीक्षाः आयोज्यन्ते। एका राष्ट्रीय परीक्षा वर्तते, राष्ट्रीयपात्रता परीक्षा इति। अपरा संस्कृतविश्वविद्यालयैः एकीकृता एका परीक्षा आयोज्यते। तत्र त्रयः संस्कृतविश्वविद्यालयाः वर्तन्ते। तैः विश्वविद्यालयैः एकीकृता एका परीक्षा आयोज्यते, यत्र जनः उत्तीर्णश्चेत् त्रिषु विश्वविद्यालयेषु क्वचिदपि सः भागं ग्रहीतुम् अर्हति शोधाय इति। एवं राज्यीय अपि शोधाय काचित् परीक्षा आयोज्यते। अथ च प्रत्येकं विश्वविद्यालयेन विश्वविद्यालयस्तरे अपि काचित् परीक्षा आयोज्यते। एवं विविधाः परीक्षाः वर्तन्ते, परन्तु वैदेशिकछात्राणां कृते परीक्षा अपेक्षया कश्चित् भिन्नोपि मार्गः तत्र तावत् प्रदत्तः वर्तते, विशेषव्यवस्था वर्तते। अत्र परीक्षायाम् उत्तीर्णाः ये छात्राः वर्तन्ते तेषां सूचीकरणम्, अथ च सूचीकरणानन्तरं ये श्रेष्ठतमाः तेषां पञ्जीकरणम् अनया रीत्या शोधे प्रवेशः क्रियते। अनुसन्धाने भाषा सर्वैः संस्कृतविश्वविद्यालयैः प्रायः संस्कृतमेव गृह्यते।
अथापि येन केनचित् कारणेन तत्र तत्र विश्वविद्यालयेषु अन्या अपि भाषाः दृश्यन्ते। क्वचित् हिंदी बहुलक्षेत्रे हिंदी भाषा अपि तत्र तत्र विश्वविद्यालयेषु दृश्यमानाः सन्ति। अथ च अस्माकं सम्पूर्णानन्द संस्कृत विश्वविद्यालये म्यांमार इत्यादि देशेभ्यः थेरवादं पठितुं केचन छात्राः समागच्छन्ति दर्शनांशे इति कृत्वा तेषां कृते पाली भाषा काचित् अङ्गीकृता वर्तते। एवं इतः अतिरिक्तमपि कैश्चित् विश्वविद्यालयैः स्थानीया भाषा अपि अङ्गीकृता वर्तते। वैदेशिकभाषासु अंग्रेजी भाषा क्वचित् अनुमता वर्तते। अस्माकं विश्वविद्यालये तिब्बती भाषायामपि शोधकार्यं प्रचलति। एवं शोधकार्यं समीचीनतरं भवतु इत्येतदर्थं शोधस्य प्रविधिः कः इति अंशम् अवगमयितुं विश्वविद्यालय अनुदान आयोगेनैव षाण्मासिकः पाठ्यक्रमः सर्वैरपि विश्वविद्यालये आयोजनीयः इति कृत्वा निर्धारितं वर्तते। अयं पाठ्यक्रमः अस्माभिः आयोज्यते। षण्मासाः अस्य कालाः सन्ति। अथ च श्रमाङ्कः अत्र क्रेडिट् इति यदुच्यते 12 श्रमाङ्काः वर्तन्ते। तत्र विषयत्रयं तावत् पाठ्यते। इदानीं नेपाली अयं प्रस्तावः आगतः इति श्रुतं, सम्भवतः अत्र आरब्धं नास्ति। अनुसन्धानविधिः 4 श्रमाङ्काः। वैषयिकानुसन्धानं तत्तद्विषयक अनुसन्धानविषये किञ्चित् विशिष्टम् अस्ति चेत् तत्रापि, अथ च अनुसन्धानस्य प्रस्तुतिः कया रीत्या भवतु इति कृत्वा यः अंशः वर्तते तत्र 4 श्रमाङ्काः। एवम् अनया रीत्या अस्माभिः तावत् शोधपाठ्यक्रमः तत्र आयोज्यते। अत्र परियोजना लेखनमपि अस्मिन् पाठ्यक्रमे काचित् भवति। परीक्षा अथ च अस्य पाठ्यक्रमस्य पृथक् परीक्षा भवति। अस्मिन् पाठ्यक्रमे अपि अवश्यम् उत्तीर्णेन भवितव्यम्। अत्र पाठ्यक्रमे अवश्यं यथा कक्षासु अस्माभिः उपस्थित्यादिकं दृश्यते तथैव अत्र उपस्थित्यादिकमपि परिशील्यते। परीक्षितस्य मूल्याङ्कनम् अथ च तत्र प्रमाणीकरणम्। इदं प्रमाणपत्रम् अस्माभिः शोधप्रबन्धे निवेश्यते। शोधप्रबन्धे इदं प्रमाणपत्रं प्रत्यक्षतया निवेशनीयम् इति आवश्यकता प्रदर्शिता वर्तते। इतः परम् इमे छात्राः ये परिशीलिताः अथ च अध्यापिताः इदानीं ते शोधस्य प्रविधिः इत्यादिकं सर्वं ज्ञातवन्तः। तेषां कस्मिन् विषये कुत्र प्रवेशः दातव्यः इति कृत्वा निर्धारणार्थं काश्चन समितयः वर्तन्ते। तत्र विश्वविद्यालयशोधसमितिः, विभागीयशोधसमितिः, अथ च यदि आवश्यकता वर्तते चेत् प्रतिशोधमपि काचित् भिन्ना समितिस्तावत् प्रस्तूयते। एकः शोधः कश्चित् केन्द्रीय संस्कृत विश्वविद्यालये आयोज्यमानः वर्तते। तत्र नेपाल सम्बन्धी कश्चित् शोधः सः वर्तते इति कृत्वा अहं तत्र विशेषसमितौ प्रविष्टोऽस्मि। एवं यदि तथा विशेष आवश्यकता भवति चेत् विशेषसमितिरपि काचित् तत्र आयोज्यते। एवं समित्या कस्य पार्श्वे कस्य छात्रस्य शोधकार्यं भवतु इति कृत्वा निर्देशकनिर्धारणं तस्य छात्रस्य प्रस्तावानुगुणम् अस्माभिः क्रियते। प्रस्तावे यदि किञ्चित् शोधनीयं स्यात् चेत् समित्या शोधनमपि क्रियते। किञ्चित् शोधनीयं स्यात् चेत् समित्या शोधनमपि क्रियते। निर्देशकः निर्धारितश्चेत् तदनन्तरं निर्देशकेन प्रतिदिनं निर्दिश्य शोधकार्यं कारयितव्यं। प्रतिषण्मासं तस्य शोधकार्यस्य विभागीयसमितेः पुरस्तात् उपस्थापनं, तस्य प्रमाणीकरणं च कर्तव्यम्। अथ च शोधावधौ अस्मिन् शोधप्रबन्धे एव शोधपत्रद्वयं प्रकाशनीयम्। अथ च संगोष्ठ्यां कस्याञ्चित् शोधपत्रद्वयं वाचनीयमपि इत्यपि अत्यन्तम् आवश्यकम्। इदं शोधपत्रद्वयम् अथ च संगोष्ठीपत्रद्वयं प्रमाणपत्रद्वयम् अस्माभिः शोधप्रबन्धसमर्पणकाले शोधप्रबन्धेन सहैव संयोज्य समर्प्यते। तद् अत्यन्तम् आवश्यकमिति मन्यामः। अत्र तावत् शोधस्य प्रक्रिया प्रायः संस्कृतक्षेत्रे गुणात्मकशोधः एव जायते, संख्यात्मकशोधः न जायते इति नास्ति। अत्र तावत् ज्योतिष ग्रन्थेषु आयुर्वेदादिषु अपि संख्यात्मकशोधः जायमानः एव सन्ति। अथापि आधिक्येन न्यायव्याकरणादि विषयेषु
कश्चित् ग्रन्थः वर्तते, तस्य पुरस्तात् अस्माभिः किञ्चित् कार्यं कर्तव्यमिति एवमेव परिस्थितिः सर्वत्र भवति इति कृत्वा गुणात्मक अनुसन्धानानि तावत् जायमानानि भवन्ति। तत्र केचन प्रकाराः अत्र अस्माभिः द्रष्टुं शक्यन्ते। तत्र तावत् अनुसन्धात्रा कस्यचित् ग्रन्थस्य विवृत्तिः क्रियते, क्वचित् समीक्षा क्रियते। समीक्षा इत्युक्ते ग्रन्थे विद्यमानस्य अर्थस्य शङ्कोत्थापनपूर्वकं तस्य निराकरणम् अथ च ग्रन्थस्य समर्थनं। क्वचित् तुलनात्मकम् अध्ययनं क्रियते, क्वचित् समालोचना क्रियते, क्वचित् विश्लेषणं क्रियते। अथ च अत्र तावत् मया भेदत्रयं प्रदर्शयितुम् इष्टमस्ति। सर्वत्र उक्तः पदार्थः पुरस्तात् वर्तते, उक्तस्यैव कथनमस्ति। कथनस्य प्रकारस्तावत् भिन्नः कश्चित् वर्तते। उक्तस्य कथने तावत् चत्वारः प्रकाराः। दुरुक्तस्य कथनं, दुरुक्तं नाम ग्रन्थकर्त्रा उक्तं परन्तु तत् स्पष्टतया नोक्तम्, अन्यत्र क्वचित् उक्तं स्यात्, प्रसङ्गान्तरे उक्तं स्यात्, तादृशं भवति। तदानीं क्वचित् ध्वन्या उक्तं स्यात्, क्वचित् व्यञ्जनया उक्तं स्यात्, ग्रन्थकारस्य इदं मन्तव्यं वर्तते इति कुतश्चित् अवगतं चेत् तद् दुरुक्तं भवति। अनुक्तम् इत्युक्ते क्वचित् ध्वन्या अथवा अन्येन केनचित् प्रकारेण कुतश्चिदपि अवगन्तुं न शक्यते, परन्तु अस्मिन् ग्रन्थे अवश्यं तत् निवेशनीयम् इति क्वचित् पङ्क्त्यन्तरं दृष्ट्वा अवगम्यते इति तद् अनुक्तं भवति। एतेषां सर्वेषां कथनं यद् वर्तते तदस्माभिः क्रियमाणं वर्तते। तेषाम् अत्र नामधेयपुरस्सरम् आसीत्, मया किञ्चित् लघुविवरणमपि प्रदत्तम्। अनया रीत्या शोधकार्याणि प्रचलन्ति सन्ति। अत्र तावत् अस्मिन् निर्दिष्टे शोधकार्ये समर्पणात् पूर्वम् अस्माभिः एका सङ्गोष्ठी आयोज्यते। सङ्गोष्ठी नाम यथा अस्माभिः विषयविशेषे काचित् सङ्गोष्ठी आयोजिता, तथैव एकदिवसीया एका सङ्गोष्ठी आयोज्यते, यस्मिन् विषये सः शोधकर्ता शोधकार्यं कृतवान् अस्ति। तस्मिन्नेव विषये सा सङ्गोष्ठी आयोज्यते। सर्वेपि सिद्धतां कृत्वा तत्र सङ्गोष्ठ्यां परिचर्चां कुर्वन्ति। तत्र सर्वे सम्भूय समीक्षां कुर्वन्ति। सर्वेषाम् अनुमत्या, सर्वेषां सहमत्या पश्चात् अस्माभिः अयं शोधप्रबन्धः प्रकाशनीयः इति सभा यदि मन्यते चेत् तदनन्तरमेव अस्य शोधप्रबन्धस्य परीक्षार्हताम् अङ्गीकृत्य इदानीं परीक्षणार्थं शोधकार्यमिदं प्रस्तूयते, समर्प्यते। समर्पणानन्तरं त्रयाणां विशेषज्ञानां पुरस्तात् शोधकार्यमिदं प्रदीयते। त्रयः विशेषज्ञाः शोधकार्यं समीक्ष्य सन्तुष्टाश्चेत् तदनन्तरं वाक्परीक्षार्हताम् अङ्गीकुर्वन्ति चेदेव वाक्परीक्षां आयोजयामः। वाक्परीक्षायामपि इदं सर्वेपि प्रश्नं कर्तुं शक्नुवन्ति। तादृशी परीक्षा आयोज्यते। तत्र वाक्परीक्षायाम् अयम् उत्तीर्णः इत्युक्ते सर्वेषां सहमत्या अयं शोधप्रबन्धः वस्तुतः उपाधिदानार्हः वर्तते इति यदि सभा मन्यते चेत् तदनन्तरम् उपाधिदानार्थं संस्तुतिर्भवति, तदनन्तरम् उपाधिदानं भवति। अनया रीत्या अत्यन्तं पारदर्शितरीत्या वयं शोधकार्यं कुर्वन्तः स्मः। अत्र तावत् शिक्षानीतिका 20-द्विसहस्रतमे वर्षे शिक्षानीतिका च तावत् परिवर्तिता अभूत्। तस्याः शिक्षानीतेः प्रभावेण वयं शोधकार्ये किञ्चित् वैशिष्ट्यम् अनुभवन्तः स्मः। अत्र तावत् शोधकार्ये विविधता काचित् वर्धिता। पूर्वं वयं एकस्मिन्नेव क्षेत्रे एकस्मिन्नेव मार्गे कार्यं कुर्वन्तः आस्म इति एवं प्रतीतिरासीत्, परन्तु इदानीं काश्चन विविधताः वर्धिताः। विषयक्षेत्रे अस्माभिः काश्चन विविधताः अङ्गीकृताः, अथ च पद्धतिक्षेत्रेपि काश्चन विविधताः अस्माभिः अङ्गीकृताः। शोधकर्तारः अपि अस्माभिः अत्र भिन्नाः दत्ताः। एवं राष्ट्रीयशिक्षानीतेः प्रभावेण तत्र तावत् विविधता अस्माभिः परिलक्ष्यमाणा वर्तते। अत्र उल्लेखनीयानि कानिचन परिवर्तनानि अस्माभिः अनुभूतानि। केन्द्रीयसंस्कृतविश्वविद्यालयेन गतवर्षत्रयात् प्राक् एकः तावत् आदेशस्तावत् प्रकाशितः यत् कश्चिदपि शोधकार्यं कर्तुम् इच्छति चेत् पारम्परिकविषयेषु शोधकार्यम् अस्माभिः कर्तुं नैव दास्यते। भवद्भिः पाण्डुलिपौ शोधकार्यं कर्तुम् इष्यते चेत् तत्र सहर्षम् अनुमतिर्वर्तते। यदि पाण्डुलिपिर्न वर्तते भवतां शास्त्रसम्बद्धं चेत् भवद्भिः तादृशं शोधकार्यं
प्रस्तोतव्यं यत् शोधकार्यं वस्तुतः आधुनिकसमस्यानां समाधानार्थं भवतु तदानीमेव शोधकार्यं वयम् अनुमन्स्यामहे इति कृत्वा तैः दृढता तावत् प्रदर्शिता। तदर्थं विशेषाः कार्यशालाः अपि आयोजिताः छात्राणाम् अभ्यासाय। ते शोधकार्यं स्वकीयं निर्धारयितुं शक्नुयुरिति एवं पाण्डुलिप्यध्ययने कश्चित् आग्रहः तत्र तावत् प्रदर्शितः। सोमनाथ संस्कृत विद्यालयेन अपि पाण्डुलिपिविषये विशेषकार्यं क्रियमाणम् अस्ति। केचन स्तराः निर्धारिताः। तिनी स्तरहरूलाई मैले औपाधिक स्तर भनेको हो। तिनी हाम्रो शासनको डकुमेन्टमा स्पष्टतया उल्लेखित हुन्छन्। त्यो आधारले नै उनीहरूले नियम नीतिहरू बनाउने गर्छन्। त्यही हिसाबले मैले पनि यहाँ जोडेको। उत्तीर्ण गरेको कक्षालाई उपाधि भनिन्छ। उत्तीर्ण गरेको कक्षा उत्तीर्ण गरेको कक्षा भन्नाले पनि उपाधि काल हो। त्यसलाई स्तर प्राथमिक माध्यमिक भनिन्छ नि, त्यो नाम पनि त्यही आएकै छ। त्यो स्तर हो। त्यसमा बालक क्रीडा पनि एउटा उपाधि उनीहरूले निर्धारण गरेको छ। त्यसमा पहिला हामीहरू प्रथम कक्षामा प्रवेश गर्थ्यौँ होइन, पुस्तक लिएर पढ्न जान्थ्यौँ। अब त्यो पुस्तक लिएर पढ्न जानुभन्दा पहिलाको तयारीलाई पनि अध्ययन भनेर अहिले शिक्षा नीतिले स्वीकार गरेको छ। यसले बालक क्रीडा भनेर एउटा राखेको छ। त्यो पनि उपाधिको रूपमा ग्रहण गरेको भएको हुनाले त्यो मैले लिएको हो। स्नातकोत्तर कक्षा आचार्य कक्षा जसलाई भन्छन् त्यसलाई प्रायः व्यवहारमा परास्नातक अथवा स्नातकोत्तर भनेर भन्ने गरेका हुन्छन्। अब शास्त्रीय आचार्य भन्दाखेरि कहिलेकाहीँ के हुन्छ भन्दाखेरि दक्षिण भारतमा शास्त्रीय आचार्य यस्तो उपाधि नदिएर विशारद यस्तो केही अर्कै प्रकारको पण्डित यस्तो उपाधि दिएको हुन्छ। काव्य तीर्थ होइन, त्यस्तो केही उपाधि दिएको हुन्छ। अब सबै संस्कृत विश्वविद्यालयहरूलाई समेटेर हेर्दाखेरि त्यो मैले एउटा त्यस्तो शब्द प्रयोग गर्नुपर्ने जो सबै विश्वविद्यालयहरूमा लगभग चल्छ। त्यो हिसाबले मैले शास्त्रीय आचार्य शब्द प्रयोग नगरेर स्नातक अथवा स्नातकोत्तर शब्द प्रयोग गरेको हो। 55 अङ्क र 50 अङ्कमा यदि अङ्क निर्धारण भएको छैन भने नेपालमा त्यो निश्चित नै हामीले अङ्क निर्धारण पछि अगाडि बढ्नु राम्रो लाग्छ मलाई। किनकि विषयमा विज्ञता प्राथमिक योग्यता हो शोधको लागि। यदि विषय नै आफ्नो विषय नै जानेको छैन भने त्यो विषयमा शोध कसरी गर्ने? अतः विषय विज्ञता प्रथम योग्यता भएको हुनाले यदि अङ्कको माध्यमले पनि हामी विज्ञता निर्धारण गर्न सकिन्छ भने त्यो अङ्कलाई हामीले औपचारिक रूपमा राख्न राम्रो हुन्छ। मेरो सुझाव त्यही छ कि नेपालका विश्वविद्यालयहरूमा पनि यो 55% अङ्क जो राखेको छ त्यसलाई अझै अगाडि पनि बढाउन सकिन्छ भने त्यो अझै राम्रो होला। प्रथम श्रेणीमा उत्तीर्ण भएको मान्छे मात्रै शोध प्रबन्ध लेख्न सक्छ, त्यस्तो यदि गर्न सकिन्छ त्यो व्यावहारिक हुन्छ भने व्यवहार हजुरले विचार गर्नुपर्छ। त्यो व्यावहारिक यदि हुन सक्छ भने शोधको स्तरमा शोधको गुणवत्तामा अझै राम्रो आउँछ कि भन्ने एउटा सम्भावना छ। विश्वविद्यालयमा लेखिएका शोधहरू अन्तर्जालमा उपलब्ध भएनन् भन्ने एउटा समस्या उहाँले व्यक्त गर्नुभयो। निश्चित नै यो समस्या सम्पूर्णाङ्गको लागि थियो। कारण के थियो भन्दाखेरि धेरै शोध प्रबन्धहरू हामीसँग एकत्र भइसकेका छन्। किनकि आजदेखि शोध हामीले सुरु गरेको होइन, धेरै पहिलेदेखि विश्वविद्यालयले शोध सुरु गरेको हो। अहिले विगत 5 दिनदेखि यो संयोगको कुरा हो, उहाँले सोध्नु पनि भयो अनि काम पनि चलिरहेको छ। विगत 5 दिनदेखि मैले आफ्नै आँखाको सामने प्रतिदिन कति गर्न सक्छस् भनेर एउटा विशेषज्ञलाई शोधगङ्गा भन्ने एउटा त्यहाँ व्यवस्था छ, त्यसमा अपलोड गर्नको लागि लगाएको छु। अनि त्यसमा चाहिँ प्रतिदिन न्यूनतम 11 शोध मैले हाल्छु भनेर उहाँले प्रतिज्ञा गर्नुभएको छ कर्मचारीले। त्यो प्रतिदिन 11 शोध अहिले गइरहेको छ। अहिले सम्भवतः हजुरले त्यो शोधको सङ्ख्या धेरै देख्न सक्नुहोला। अब यो क्रम समाप्ति पर्यन्त जानेछ। लगभग 1 महिना 1.5 महिनामा यो क्रम पुरा हुनेछ। त्यो अरू यदि थप कर्मचारी अपेक्षित छन् भने त्यसलाई पनि हामीले त्यो योजित गरेर यथाशीघ्र यसलाई पुरा गर्ने भन्ने हाम्रो प्रयास छ। हाम्रो शोध पत्रिकाको 30 वर्षका सबै प्राचीन प्रतिहरू
हाम्रो वेबसाइटमा उपलब्ध छ शोध पत्रिकाको, त्यो हजुरहरूले देख्न सक्नुहुन्छ। पृष्ठपेषणको विषयमा उहाँले कुरा गर्नुभयो। यो समस्या त निश्चित नै हो। त्यही समस्याको समाधानको लागि नै प्लेगरिजम अथवा अनेक शोध प्रक्रियाहरू अनि त्यो समीक्षाहरू त्यो सबै हामीले त्यसैको लागि राखेको हो। त्यो निकषमा कसौटीमा कसेर अनि मात्रै शोध प्रबन्धलाई अगाडि प्रेषित गरौँ भन्ने व्यवस्था हामीहरूले गर्न खोजेको हो। अन्ततोगत्वा शोधकर्ता अनि शोध निर्देशक यिन दुईटाको इमान्दारीमा नै शोध लेखिन्छ भन्ने कुरा यो चाहिँ परम सत्य हो। जति समिति लगाए पनि, जति समीक्षा गरे पनि, जति गरे पनि हजुरको शोध मैले अनि मेरो शोध हजुरले गर्नै पर्ने कुरा व्यावहारिक कुरा हुन्छ। त्यसको कारण शोधको गुणवत्तामा कमी आइरहेको हामीले देखिएको छ। त्यो व्यावहारिक समस्या हजुरले पनि अनुभव गर्नुभएको छ। त्यो व्यावहारिक समस्यालाई कसरी समाधान गरौँ भन्ने एउटा प्रकारले हामीले यो प्लेगरिजम शोधगङ्गा जस्ता यन्त्रहरूको माध्यम स्वीकार गर्न खोजेको हो। कृष्ण गुरुज्यूले पाण्डुलिपिको विषयमा अलिकति सराहना गर्नुभयो। मलाई नेपालमा पनि सुझाव दिन मन लागेको छ कि मैले स्वयं पाण्डुलिपिको विषयमा सम्पूर्ण संस्कृत विश्वविद्यालयको अध्ययनको लागि मैले स्वयं दायित्व लिएको हुँ। भारतीय ज्ञान परम्परा केन्द्र भनेर त्यहाँ एउटा केन्द्र खोलिएको छ। विगत 4 वर्षदेखि त्यो केन्द्र काम गरिरहेको छ। त्यो केन्द्रमा अहिलेसम्म मेरो प्रधान गवेषकत्वमा 45 पाण्डुलिपिहरूलाई अध्ययन गरेर अनि तिनीहरूलाई समीक्षा गरेर अहिलेसम्म मैले 5वटा पुस्तक प्रकाशनको लागि तयार गरेको छु। एउटा पुस्तक अहिले फाइनल भएर त्यो समीक्षामा गएको छ। मैले त्यो पाण्डुलिपिहरू गरेको सम्पादन गरेका सम्पादित ग्रन्थहरू भारत सरकारको दिल्लीमा रहेको शिक्षा मन्त्रालयबाट नै प्रकाशित हुने व्यवस्था गरिएको छ। त्यसमा शिक्षा मन्त्रालयबाट प्रकाशित हुनुभन्दा पहिला समीक्षाको क्रममा ती ग्रन्थहरू छन्। त्यो ग्रन्थहरूलाई समीक्षा गरेर अनि प्रकाशन योग्य ठहराएपछि मात्रै अनि त्यो प्रकाशित गर्ने क्रममा छ। पाण्डुलिपिको यो क्रम अगाडि पनि हामी जारी राख्नेछौँ र म विशेषतः पाण्डुलिपिमा विगत 4 वर्षदेखि औपचारिक रूपमा हुन त मेरो अध्ययन वैदिक अध्ययन जुन छ त्यो सबै पाण्डुलिपिमा नै भएको हो। त्यही भएर पाण्डुलिपिदेखि म धेरै मित्र पहिलेदेखि नै थिएँ, अध्ययन कालदेखि नै। त्यो कारणले पाण्डुलिपि मैले केही गर्न खोजेको। त्यो दृष्टिले म नेपाललाई पनि आग्रह गर्न चाहन्छु, यहाँका विश्वविद्यालयलाई। नेपालमा यति धेरै पाण्डुलिपिहरू छन्, यति दुर्लभ पाण्डुलिपिहरू छन्, सङ्ग्रहित छन्, सुरक्षित छन्। तिनी पाण्डुलिपिहरूमा यदि हाम्रा शोध केन्द्रित भयो भने कई वर्षसम्म हामीहरूले त्यो शोधको गुणवत्तामा अझै धेरै लाभ प्राप्त गर्न सकिन्छ जस्तो लाग्छ। किनकि व्याकरण शास्त्रमा नागेश भट्टले गरेका सिद्धान्तको समीक्षा अथवा मनोरमाको समीक्षा, तेस्रो समीक्षा, यो समीक्षा जति कार्यहरू धेरै भइसकेका छन्। नभएका कार्य पनि धेरै अहिले त्यस्तो आवश्यक जस्तो लाग्दैन। त्यो ग्रन्थ अनुपूर्वी अध्ययन गरेर त्यसलाई धारण गर्नु मात्रै पर्याप्त छ। अरू शोध यदि गर्नु छ भने नयाँ ग्रन्थहरूलाई उद्भावन गर्नु त आवश्यक जस्तो लाग्छ। म नेपाललाई यो आग्रह गर्छु। फर्मेटको विषयमा हजुरहरूले जिज्ञासा गर्नुभयो, कस्तो फर्मेट गरेको, आफैले बनाएको हो कि भन्ने कुरा। वस्तुतः यो फर्मेट बनाउने विश्वविद्यालय अनुसन्धान आयोगबाट प्रस्तावित एउटा विशेष समितिले प्रारूप बनाउने हो। त्यो समितिले प्रस्तावित गरेको प्रारूपलाई विश्वविद्यालय अनुसन्धान आयोगले सबै विश्वविद्यालयहरूलाई प्रस्तावित गर्छ। शोधको लागि यस्तो प्रारूप हुन सक्छ भन्ने उहाँ एउटा प्रस्ताव केन्द्रबाट आउँछ। त्यो प्रस्ताव राज्यले समीक्षा गर्छ। राज्यको समीक्षा समितिले आफ्नो राज्यको हिसाबले केही परिवर्तन यदि गर्नु छ भने त्यो परिवर्तन गरेर, यदि गर्नु आवश्यक छैन भने नगरिकन त्यो राज्य विश्वविद्यालयहरूलाई वितरित गर्छ। राज्य विश्वविद्यालयको जो कार्य परिषद हुन्छ, विद्या परिषद हुन्छ, त्यो कार्य परिषद विद्या परिषद जो विद्वानों समुदाय विश्वविद्यालयभित्र रहेको हुन्छ, त्यो निकायले राज्य विश्वविद्यालयले प्रस्तावित गरेको शोध प्रारूपलाई आफ्नो विश्वविद्यालयको प्रकृतिको हिसाबले
त्यो प्रारूपलाई अलिकति आंशिक संशोधन अथवा पूर्ण संशोधन जस्तो अपेक्षा छ त्यस्तो गरेर त्यहाँ लागू गर्छ। अनि त्यो लागू भएको जो नीति हो, त्यो लागू भएको जो प्रविधि हो, त्यो प्रविधिले सम्पूर्ण विश्वविद्यालयले पालना गर्नुपर्छ। यो हाम्रो एउटा औपचारिक क्रम हो। यसै क्रमले हामीहरूले स्वीकार गरेको हो। अब वस्तुतः यसको मूल के भयो भन्दाखेरि त्यो शिक्षा मन्त्रालय अथवा अनुसन्धान आयोगले गठित गरेको समिति कस्तो भन्ने कुरा भयो। अहिले समितिको यदि विचार हेरौँ भन्दाखेरि कस्तो छ भने अहिले निर्धारित भएका जति समितिहरू छन् लगभग भारत केन्द्रित विचारधारा भएका समितिहरू अहिले आएका छन्। तिनी समितिहरूले गरेको कार्य पनि लगभग भारत केन्द्रित भएको छ। त्यसकारणले नै हामीले शिक्षा नीतिमा हाम्रा पुर्ख्यौली आचार्यहरूको नाम हामीले देख्न सकेका छौँ। गुरुकुल पद्धति जस्ता नामहरू त्यो शिक्षा नीतिमा प्रविष्ट भएका हामीहरूले देखेका छौँ। संस्कृत विश्वविद्यालयहरूलाई विशेषतः उद्देश्य गरेर केही आग्रह गरेको कुरा हामीले शिक्षा नीतिहरूमा देखिरहेका छौँ। त्यही भएर आशा छ कि अधिकतम भारतीय हो परन्तु अझै पनि संस्कृत विश्वविद्यालयहरूले संस्कृत क्षेत्रमा अथवा हाम्रो पाली क्षेत्रमा भएका जति पनि ग्रन्थहरू, प्राचीन ग्रन्थहरू छन् तिनी ग्रन्थहरूको समीक्षा गरेर हाम्रो शुद्ध पारम्परिक शोध पद्धति के हो भन्ने एउटा निर्धारण गर्ने क्रममा हामीले चरण उठाइसकेका छौँ। अघिल्लो चरणमा म लगभग दोस्रो चरण भइहाल्यो, किनकि एउटा सङ्गोष्ठी त्यता अर्को सङ्गोष्ठी यता, अब हुनसक्छ अघिल्लो सङ्गोष्ठी उता होस्। यसै गरी हामीहरू मिलेर यो विषयलाई अगाडि बढाउँ र यथाशीघ्र हाम्रो एउटा नीति निर्धारण गरौँ अनि सबै विश्वविद्यालयहरूमा त्यसलाई लागू गरौँ। धेरै धेरै धन्यवाद प्रश्न गर्नको लागि, समीक्षा गर्नको लागि। ज्ञान परम्परा इति एका क्रान्तिस्तावत् नूतनशिक्षानीतेः आगमनानन्तरं वर्तते। तत्र भारतीयशिक्षा ज्ञानपरम्परायां अस्माकं भारतीयग्रन्थाः ये वर्तन्ते तैः सह सम्बद्धेनैव शोधेन भवितव्यमिति कश्चित् सर्वविषयकशोधेषु आग्रहः दृष्टः। तेन कारणेन मूलं यदा यस्य कस्यचित् ज्ञानस्य पश्यन्ति तदानीं भारतसम्बद्धं कर्तव्यं चेत् संस्कृतग्रन्थेषु अवश्यं द्रष्टव्यम् अभूदिति कृत्वा संस्कृतक्षेत्रे शोधकार्ये अस्माकं रुचिः अधिका वर्धिता वर्तते। पत्रिकानां सूचीकरणं यत् कृतमस्ति तेनापि पत्रिकासम्बन्धी शोधकार्यं प्रवर्धितं वर्तते। औद्योगिकसंस्थानेषु संस्कृतं निवेशितम् इति कृत्वा तत्र प्रौद्योगिकसंस्थानेषु IIT इत्यादिषु संस्कृतस्य एकः अध्यापकः नियोजितः। तेन कारणेन संस्कृतक्षेत्रे प्रौद्योगिकक्षेत्रे कार्यं कुर्वन्तः ये सन्ति तेषामपि रुचिः वर्धिता। तेन कारणेन संस्कृत शोधकर्तॄणां संख्या वर्धिता वर्तते। तत्र संस्कृतक्षेत्रे शोधप्रवृत्तिः वर्धिता वर्तते। बहुविषयकाध्ययनस्य कृते विशेष आग्रहः शिक्षानीतौ वर्तते इति कृत्वा संस्कृतक्षेत्रे अधीयानाः ये छात्राः वर्तन्ते ते आधुनिकक्षेत्रे शोधकार्यं कर्तुम् इदानीं प्रवृत्ताः सन्ति। विशेषतः AI इत्यादिषु अपि अस्माकं छात्राः प्रवर्तमानाः सन्ति। मम संज्ञाने एव छात्रद्वयं IIT मध्ये मम पार्श्वे एव व्याकरणादिकं सर्वं परम्परया अधीत्य IIT इत्यत्र ते शोधकार्यं कुर्वन्तः सन्ति। तत्र तावत् अत्र यन्त्रे इदं स्लैड् यदा चलति तस्य आगमनस्य प्रकाराः बहवः भवन्ति, अस्माभिः दृश्यते। कयाचित् भिन्नया रीत्या स्लैड् आगच्छति। तो आगमनस्य ये प्रकाराः, गतेः ये प्रकाराः सन्ति तान् प्रकारान् विश्लेषयितुं कश्चित् छात्रः गत्यर्थकधातुषु अनुसन्धानं कृत्वा यान्त्रिकप्रयोगेषु तेषां गत्यर्थकधातूनां कथं प्रवेशः भवितुमर्हति इति शोधं कुर्वन् आसीत्। एवम् इदानीं शाब्दबोधप्रक्रिया या अस्माकं वर्तते तस्याः प्रक्रियायाः अवलम्बनेन अस्माभिः इंटरनेट्तः अनुवादः यः क्रियते तस्मिन् अनुवादे इतोपि सारल्यं यन्त्रेण अनुभूयेत। तदर्थं संस्कृतक्षेत्रे शाब्दबोधस्य प्रक्रिया वर्तते, तस्मिन् क्षेत्रेपि बहुविधः शोधाः जायमानाः सन्ति। एवं तत्र प्लेगरिजम् अपि अत्यन्तम् अस्माभिः काठिन्येन अनुभूयते, अङ्गीक्रियते इति कृत्वा अस्माभिः तस्मिन् क्षेत्रेपि शोधलेखकस्य जागरूकता प्रदर्शिता अग्रे सारयामः। इदानीं
अन्तिममिदं वर्तते। अत्र तावत् अस्माकम् अग्रिमशोधस्य कृते का योजना वर्तते विश्वविद्यालयानाम् इत्यस्मिन् विषये यथा अस्माभिः इदं प्रथमतया अत्र अस्मिन् विश्वविद्यालये नेपालसंस्कृतविश्वविद्यालये सम्भूय अस्माकं शोधपद्धतिः काचित् स्यात् इति अस्माभिः किञ्चित् मन्थनं क्रियमाणमस्ति। अनयैव रीत्या भोपालपरिसरे केन्द्रीयविश्वविद्यालयेन एका संगोष्ठी यथा अस्माकम् अवधारणा इदानीं वर्तते, अस्यामेव अवधारणायां स्थित्वा एका संगोष्ठी इतः पूर्वम् आयोजिता वर्तते। तस्याः संगोष्ठेः अनुवर्तनमपि जायमानमस्ति। पुनः अपरापि संगोष्ठी आयोजनीया, तत्र किञ्चित् निर्धारणं कर्तव्यमिति अस्माभिस्तावत् चिन्त्यमानमस्ति। तत्र तावत् भारतीया शोधपद्धतिः का स्यात्, अथ च तद्रीत्या वयं कथं शोधनीतिं निर्धारयितुं शक्नुमः, अथ च शोधनीत्यनुसारं तस्य अनुपालनं कथं कर्तुं शक्नुमः, शास्त्रेषु तत्र भिन्नभिन्नशास्त्रेषु शोधनीतिः कीदृशी अस्माकं पूर्वजैः आश्रिता इत्यस्मिन् विषये अस्माकम् अनुसन्धानं जायमानमस्ति। अथ च समसामयिकशोधानां कृते अस्माकं छात्राणाम् इतोपि सारल्यं स्यात्। तदर्थं संस्कृतविश्वविद्यालयेषु अपि आधुनिक प्रयोगशालाः संस्थाप्यमानाः सन्ति। तत्र प्रशासनेन शासनेन च तस्य कृते वित्तीयसहयोगः अपि दीयमानः अस्ति। अनया रीत्या वयं सर्वेपि स्वकीयशोधपद्धतेः विषये इतोपि जागरूकाः जाताः स्मः। यद्यपि इदानीं शोधपद्धतयः शोधनीतयः याः काश्चन वर्तन्ते भारतीयत्वेनैव गृहीताः वर्तन्ते, अथापि पाश्चात्यप्रभाविताः शोधनीतयः वर्तन्ते इति कृत्वा भारतीया शोधनीतिः यथा स्यात् तदर्थं वयं यत्नं कुर्वन्तः स्मः। मन्ये तत्रापि इयम् अवधारणा आरब्धा, अत्रापि इयम् अवधारणा आरब्धा। अस्माभिः नेपालस्थैः विद्वद्भिः भारतस्थैः विद्वद्भिः पौरस्त्यशोधपद्धतिं निर्माय वयं सर्वेपि सम्भूय स्वकीयशोधपद्धत्या वयं शोधकार्यं कर्तुं शक्नुमः। वयं सम्भूय एकत्र स्थित्वा इदम् अग्रे शीघ्रं वयं प्रकाशयितुं शक्नुमः इति मन्ये। एतावदेव उक्त्वा अहं स्वकीयानि वचांसि अत्रैव उपसंहरामि। अत्र अवसरं दत्तवद्भ्यः सुधनमहोदयेभ्यः विशेषतः तेषां वारं वारम् आग्रहेण अहं समुपस्थितः तेषां कृते बहु धन्यवादान् वितरितुम् इच्छामि। अथ च मया सह अस्मिन् कार्यक्रमे ये जनाः आचार्याः अत्र समवेता अभूवन् सर्वेषां कृते अहं विशेषतः धन्यवादान् प्रयच्छामि। सर्वेभ्यो धन्यवादाः। नमस्कारः। जय